बालकाः सर्वेपि अत्र आगत्य संस्कृतभाषायां भाषणं यदि कुर्वन्ति तत्र देवलोकः प्राप्यते सर्वेषां कृते। अस्मद्वंशः अपि वृद्धिर्भवति। किमर्थमिति चेत् इदानीं मोहन नाम श्यामलमोहनः यत् उक्तवन्तः तत् सर्वमपि अस्माकं संस्कृतभाषायामेव अस्ति, न कुत्रापि न भवति। किमर्थमिति चेत् संस्कृतभाषायां यत् विज्ञानमस्ति, यत् युद्धशास्त्र अनन्तरम् अर्थशास्त्र इत्यादिकं सर्वमपि संस्कृतभाषायामेव अस्ति। उदाहरणार्थं निमेषत्रयमेव स्वीकरोमि, क्षम्यताम्। वर्णमाला अस्ति किल, आतु क्षत्रज्ञ। तत्र वर्णमालायां ये वर्णाः सन्ति तस्मिन् वर्णाः वयं स्वीकुर्मः, तत्र एव अस्माकं संस्कृतं कदा अस्ति कुत्र अस्ति इति वयं वक्तुं शक्नुमः। उदाहरणार्थम् अल्पप्राणाः महाप्राणाः इति संस्कृतभाषायाम् अस्ति, सर्वत्र अपि अस्ति। तत्र कचट तप कवर्गमस्ति। कवर्गे क ख ग घ ङ इत पञ्चमेव स्वीकृतं। तत्र ख इति अस्ति किल, यत्र कुत्रापि वा ख इत्यक्षरमस्ति चेत् तत् संस्कृतभाषा इति जानन्तु। क ख द्वितीय महाप्राण खड्गं संस्कृतपदमेव किल। एवं क ख ग एकैकमेव वदामि, सर्वं न वदामि, समयः नास्ति। गच्छतु गच्छतु भवान् इति ते मां बहिः प्रेषयन्ति तस्मादेव। ख खड्गं संस्कृतं, एतादृश ख अक्षरं यत्र अस्ति तत् संस्कृतपदमिति मन्यन्तु। अनन्तरं ग घ गर्जनं, गर्जनम् इति संस्कृतपदमेव। सिंह गर्जनं न मम गर्जनं, सिंहगर्जनमेव। अनन्तरं कक्ख गग्ग ङ इत्यपि संस्कृतपदमेव। एक कवर्गे त्रीणि अक्षराणि संस्कृतपदानि यत्र सन्ति, त्रीणि अक्षराणि यत्र सन्ति, तेलुगु भाषायां वा कन्नड भाषायां वा यत्र कुत्रापि वा एकस्य वर्गस्य कवर्गस्य त्रीणि अक्षराणि, एवं पञ्चवर्गाणि सन्ति। पञ्चवर्गाण्येषु अपि अत्र कक्ख गग्ग ङ च छ च अत्र छत्रं ज्ञायते किल, छत्रं छाया छ झ झ झङ्कारं झुम्मन्दिनादं झं झकारम्। एवं संस्कृतं। झषः, झषः नाम मीनः मत्स्यः, झकारम्। अनन्तरं फ तट्फ कण्ठम् इत्यपि संस्कृतम्। एवमेव थ थ थ यथा तथा, यथा राजा तथा प्रजा, तकारमपि। धकारं धन्यवादाः, धन्यवादाः। धान्यम् उपाध्यायः, अध्यापकः इत्यादीनि सर्वाण्यपि संस्कृतमेव। तत्तद् फलं भयं। यकारं यत्र पूर्वे वर्तते, यकारं पदात् पूर्वमेव वर्तते, तदपि संस्कृतपदमेव। यत्नं तत् संस्कृतपदं। यागं संस्कृतपदं, यज्ञं संस्कृतपदं, योगं संस्कृतपदं। यकारः यत्र पदस्य आदि वर्तते तत्र संस्कृतपदमिति मन्तव्यम्। अनन्तरं
క్ష इति क्षयरोगं क्ष क्षेमं क्षामम् इत्यादिकं वर्णमालायामेव बहूनि पदानि दृश्यते चेत् हा महाप्राणमस्ति संस्कृतपदम् इति निश्चयं कर्तुं शक्यते। एवं अन्यपदान्यपि वदामि। देश इति पदमस्ति, देशः इति पदं, तस्य उपसर्गः योजनं कृतं चेत् बहवः पदाः बहूनि पदानि आगच्छन्ति। उदाहरणार्थं देशः इति पदं संदेशं सन्देशम्, उपदेशम् उपदेशम्, आदेशं सन्देशम् उपदेशं प्रदेशम् इत्यादि बहूनि पदानि भवन्ति। एवं चरधातुः संचारं सञ्चारं, विचारम्, आचारं, गोचारं, प्रचारम् एकैकाक्षरमेव योजयतु, बहूनि पदानि एवमेव आगच्छन्ति। अत्र इदानीम् अस्माकं राज्यस्य विषये एकं वदामि। राज्यम् इति पदं संस्कृतपदं, राष्ट्रम् इति पदं संस्कृतपदं। राष्ट्रस्य पतिः राष्ट्रपतिः, सर्वोन्नतः पौरः इति अहं वदामि। राष्ट्रस्य पतिः राष्ट्रपति, राज्ये राज्यपालः, राज्यपालः गवर्नर्, अत्र प्रधानमन्त्री, अत्र मुख्यमंत्री, सचिवः मन्त्री वा भवतु, वैद्यमन्त्री, विद्यामन्त्री इत्यादिकं सर्वेपि संस्कृतपदान्येव। एवं कार्यदर्शी, उपकार्यदर्शी, संयुक्त कार्यदर्शी इत्यादि कार्यदर्शिपदमपि संस्कृतपदमेव। किमपि वा संस्कृतभाषायामेव वदन्ति, इंग्लिश डैरेक्ट् तेलुगु भाषायां नास्ति। सेक्रेटरी कार्यदर्शी, राष्ट्रपति प्रेसिडेंट, राज्यपालः गवर्नर इत्यादिकं सर्वमपि संस्कृतपदान्येव। एवं पाठशालां स्वीकृत्य अहं गच्छामि। पाठशाला, पाठशाला शकारमपि शकारमपि पाठशाला, कलाशाला, विश्वविद्यालयं, विद्यालयम् इत्यत्र आलयम् इति पदमपि संस्कृतमेव। विद्यालयं, देवालयं, शौचालयं, वैद्यालयम् इत्यादि आलयम् इति पदमपि संस्कृतमेव। एवं प्रणालिका, पाठ्यप्रणालिका चेत् तेलुगु वाचकं, वाचकं संस्कृतम्, उपवाचकं, सांघिक शास्त्रं, सामान्य शास्त्रं, शकारः अस्ति, सामान्य शास्त्रं, सांघिक घकारं, सांघिक शास्त्रं, रसायन शास्त्रं, गणितं, संकलनं, विकलनम् इत्यादि सर्वमपि संस्कृतभाषायामेव वर्तते। एवम् अध्यापकः, उपाध्यायः, प्रांशुपालः, प्रिन्सिपाल्, प्रांशुपालः, एवं विद्यार्थी, छात्रः, पुस्तकं, ग्रन्थम् इत्यादि पदानि सर्वाण्यपि संस्कृतभाषायामेव अस्ति। एकघण्टापर्यन्तम् एवमेव वक्तुं शक्यते, परन्तु समयः नास्ति। भोजन आह्वानं, भोजनार्थं भवन्तः सर्वेपि गन्तव्यमिति ते सूचितवन्तः। अहमपि गमिष्यामि, अहमपि भोजनं करिष्यामि इत्यादिकं सर्वमपि अस्ति। अनन्तरं यदि मिलामः चेत् पुनरपि अवकाशः चेत् अहं पुनरुक्तिः इति न वदामि, आगच्छामि। बहुतरः धन्यवादाः। एते त्रिवेदिनः लोकत्रयं पालयति, लोकत्रयं छात्राणाम्, अध्यापकानां, जनानाम् इत्यादि सर्वान् पालयति इति त्रिवेदी इति न त्रिलोकपालः इति अहम् उक्त्वा अहं विरमामि। सर्वेषामपि धन्यवादाः, कृतज्ञताः इति उक्त्वा अहं विरमामि।